अहो अद्यापि भारतीय संस्कृते ईदृशं गुणगानं मया श्रूयते, ईदृशं गुणगानं मया श्रूयते। किमं तत् महोदय? अद्य तु जनाः असत्यं वदन्ति, पाखण्डं कुर्वन्ति, भारतीय संस्कृति माध्यमेन स्वार्थं कुर्वन्ति। तदर्थं महोदय भवन्तः स्वयमेव पश्यन्तु। नमस्कारः। एतत् न द्रष्टु, एतत् न द्रष्टु, यं कमपि येनकेनापि माधवेन अदृश्यबाधा भवति तेषां कृते अस्ति। एतत् न द्रष्टु, एतत् न द्रष्टु, तर्हि स्वीकुर्वन्तु, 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 एतत् न द्रष्टु, एतत् न द्रष्टु, स्वयमेव पश्यन्तु, न द्रष्टु इति यस्य प्रभावम् इदानीं वयं मिलामः। श्रेयस् महोदय, महोदय कृपया वदतु अस्माकं दर्शनां कृते एतस्य प्रभावम्। मित्राणि, पूर्वम् अहं बहु उद्विग्नो अस्मि स्म, विपत्तौ अस्मि स्म, मम तु तीव्र मानसिकी पीडा आसीत्। मम भार्या मां त्यक्त्वा गतवती, परन्तु इदानीं पश्यन्तु नगरभगवित्यस्य प्रभावम्। मम भार्या मया साकं निवसति, मम शिशवः मां पापा पापा इति कथयन्ति। इतोपि पश्यन्तु, इतोपि पश्यन्तु, जयतु नृपबाबा, जयतु नृपबाबा, जयतु नृपबाबा, जयतु नृपबाबा। अस्तु अस्तु, आन्य संस्कृति नियम बुद्धा विश्व रक्षणी नज़िक